कर्तुरीप्सित तमं कर्म इति सूत्रविषये विचारः क्रियते। कर्तुरीप्सित तमं कर्म इति सूत्रं त्रिपदात्मकं सूत्रं वर्तते। अस्मिन् सूत्रे त्रीणि पदानि सन्ति। कर्तुः ईप्सिततमं कर्म, कर्तुः इति षष्ठ्यन्तं वर्तते, ईप्सिततमम् इति प्रथमान्तं वर्तते, कर्म इत्यपि प्रथमान्तं वर्तते। कर्म इति संज्ञादलं वर्तते। कस्य कर्मसंज्ञा भवति तर्हि कर्तुरीप्सिततमम् इत्यस्य कर्मसंज्ञा भवति। तत्र ईप्सिततम पदस्य सिद्धिः कथं भवति चेदुच्यते। आप धातोः सन् प्रत्यये कृते सति संयुङ्गो अनेन द्वितीये कृते सति आप स इति भवति। प्रथमं सन् भवति, सन् प्रत्ययः भवति। केन सूत्रेण? धातोरेकाचो हलादे क्रियसमभारे यङ्, अनेन तु यङ् प्रत्ययः भवति। सन् प्रत्ययः केन भवति? धातोः कर्मणः समानकार्तिकात् इच्छायां वा, अनेन सन् प्रत्ययः भवति। तर्हि आप सा इति भवति। पुनः संयोगो अनेन सूत्रेण द्वित्वं भवति। कस्य द्वित्वं भवति? तर्हि अजादि धातु वर्तते आप स इति। तर्हि किम् अजादि धातौ किं भवति? अजादि या धातुः भवति तत्र किं भवति? कस्य द्वित्वं भवति? तर्हि द्वितीये एकाचः भवति। लेकिन अजादेर् द्वितीयस्य, तर्हि सा इत्यस्य द्वित्वं भवति। आ इत्यस्य द्वित्वं न भवति। कस्य द्वित्वं भवति? सा इत्यस्य। तर्हि आप सा सा इति भवति। किं भवति? आप सा इति भवति। पुनः अत्र लोपोभ्यासस्य अनेन किं भवति? अभ्यासस्य सा इत्यस्य लोपः भवति। है कि नहीं? तर्हि किं भवति? आ सा इति भवति। अत्र आप ज्ञापृधामीत् अनेन किं भवति? ईत्वं भवति। तर्हि किं भवति? ईप्सा इति भवति। ईप्स इति भवति। पुनः ता प्रत्ययः भवति, अक्ता प्रत्ययः भवति। अक्ता इत्यत्र तायशेषः भवति, ईटागमः अस्य भवति। तर्हि ईप्सा ईप्सित इति भवति। ईप्सित। पुनः ईप्सित शब्दात् अतिशयेन ईप्सितम् ईप्सिततमम्, अतिशयेन ईप्सितम् अस्मिन् विग्रहे ईप्सित शब्दात् तम प्रत्ययः भवति। अतिशयने तमभिष्ठनौ अनेन सूत्रेण। तर्हि ईप्सिततमम् इति रूपस्य प्रयोगस्य सिद्धिः भवति। ईप्सिततमम् इत्यत्र आप धातुः वर्तते, सन प्रत्ययः वर्तते, अक्ता प्रत्ययः वर्तते, तम प्रत्ययः वर्तते। है कि नहीं? इति एते अत्र प्रकृति प्रत्ययाः सन्ति। है कि नहीं? प्रकृति वर्तते, प्रत्ययश्च वर्तते। आप सा, है कि नहीं? और आप सन, अक्ता प्रत्ययः, तम प्रत्ययः। तत्र आप धातोः कः अर्थः? तर्हि आप धातोः अर्थः सम्बन्धः। सन प्रत्ययस्य कः अर्थः? तर्हि इच्छा। सनर्थे इच्छा, इच्छायां सन प्रत्ययः भवति। तर्हि सन प्रत्ययस्य अर्थः इच्छा। अक्ता प्रत्ययस्य कः अर्थः? तर्हि अक्ता प्रत्ययस्य अर्थः विषयः। कर्मणि अर्थे अक्ता प्रत्ययः भवति। कर्म च किं भवति? अत्र च नियमश्च वर्तते। सविषयकार्थक धातु समिभ्यारे कर्म प्रत्यार्थो विषयता। तर्हि ईप्स इति किमस्ति? ईप्स इति किमस्ति? सविषयकार्थक धातु वर्तते। यतोहि ईप्स इत्यर्थः अस्य अर्थः वर्तते सम्बन्ध, इच्छा। तर्हि इच्छा किमस्ति? इच्छार्थक या धातु वर्तते ईप्स इति, स किमस्ति? सविषयकार्थक धातु वर्तते। है कि नहीं? यतोहि ज्ञान, सम्बन्ध, इच्छा, कृति एते सर्वेपि किं सन्ति? एतदर्थकाः ये धातवः भवन्ति ते सविषयकार्थक धातवः भवन्ति। है कि नहीं? ज्ञान, इच्छा, कृति। ज्ञानार्थक, इच्छार्थक, कृत्यर्थक एतदर्थक ये धातवः भवन्ति। एतदर्थकाः ये धातवः भवन्ति ते सविषयकार्थकाः धातवः भवन्ति। अन्यमा वर्तते सविषयकार्थक धातुसंज्ञारे कर्म प्रत्यार्थो विषयता। तर्हि सविषयकार्थक धातु कं वर्तते? ईप्स इति वर्तते। तद् धातुसंज्ञारे यः कर्म प्रत्ययः कः? अक्ता प्रत्ययः। तस्य अर्थः विषयताश्रयः। तर्हि अक्ता प्रत्ययस्य अर्थः विषयताश्रयः। तर्हि ईप्स इत्यस्य अर्थः, ईप्सित इत्यस्य अर्थः भवति सम्बन्ध, इच्छा, विषयताश्रयः। कै? सम्बन्ध, इच्छा, विषयताश्रयः इति अर्थः भवति। पुनश्च सम्बन्ध, इच्छा, विषयताश्रयः। पुनः तम प्रत्ययः वर्तते। तम प्रत्ययः किं करोति? अतिशयितत्वं बोधयति। तम प्रत्ययः बोधयति। नियमः वर्तते तम प्रत्ययः तर प्रत्ययश्च किं करोति इत्यत्र नियमः वर्तते। तम प्रत्ययस्य या प्रकृति तत्र प्रकारीभूतो यो धर्मः तदगत अतिशयितत्वं तरपा तमपा च द्वितीयते। है कि नहीं? तम प्रत्ययस्य या प्रकृति तत्र प्रकारीभूतो यो धर्मः तदगत अतिशयितत्वं तरपा तमपा च द्वितीयते। है कि नहीं? तर्हि तम प्रत्यय किं करोति? तम प्रत्ययस्य या प्रकृति, इसको समझिएगा। तम प्रत्ययस्य या प्रकृति तदुपस्थाप्य यो अर्थः तत्र प्रकारीभूतो यो धर्मः
तदगत अतिशयित्वम तमपा तरपा च द्योत्यते, है कि तमप के द्वारा भी वही द्योतित होता है, तरप के द्वारा भी द्योतित। तो देखो जैसे पटुतमा घटा लेते हैं एक जगह, कहाँ पटुतमा, तर्हि अत्र किमस्ति तम प्रत्ययस्य प्रकृति पटु इति तदुपस्थाप्य अर्थः पटुत्व विशिष्टः पटुः, पटुत्व विशिष्टः पटुरूपार्थः, है कि नहीं। तत्र प्रकारीभूतो यो धर्मः पटुत्व रूपो धर्मः और पटुत्व रूपो अर्थः तदगत अतिशयित्वम तमपा द्योतयति, है कि नहीं। तर्हि पटुतमा इत्यस्य अर्थः भवति अतिशयित्व विशिष्टं यत् पटुत्वम्, अतिशयित्व विशिष्टं यत् पटुत्वम्, अतिशयित्व विशिष्टं यत् पटुत्वं तदवान् इत्यर्थः, है कि नहीं। हाँ, तो अतिशय पटुत्वान् इत्यर्थः, है कि नहीं। माने अतिशयित्वं यत् पटुत्वं तदवत्वं तदवान्, है कि नहीं। तो ये देखो ये अर्थ होता है। उसी तरह से यहाँ पर भी तम प्रत्ययस्य प्रकृति ईप्सित इति तत्र तदुपस्थाप्य यह अर्थः, कः अर्थः, संबंध प्रकारिक इच्छा विषय, संबंध प्रकारिक इच्छा विषय, माने संबंध इच्छा विषय, समझे कि नहीं। संबंध इच्छा विषय यानी कि संबंध प्रकारिक इच्छा विषय, समझे कि नहीं, संबंध प्रकारक इच्छा विषय। अब देखो संबंध प्रकारक इच्छा विषय, उसमें प्रकारीभूत जो धर्म, तो देखो विषय क्या हो गया, विशेष हो गया, उसमें प्रकारीभूत दो हैं अर्थ, कौन कौन, संबंध भी है इच्छा भी है। अब कस्य अतिशयित्वम तमपा द्योतयति, किसका अतिशयित्व तमपा द्योतित करे, तो कहे तत्र संबंधस्यैव अतिशयित्वम तमपा द्योतयति, इच्छायाः अतिशयित्वम तमपा न द्योतयति। यदि इच्छायाः अतिशयित्वम तमपा द्योतयति तर्हि देवदत्तः कारागारं गच्छति, अत्र कारागारम् इत्यस्य किं, कारागार इत्यस्य कर्मसंज्ञा न भविष्यति, यतोहि कारागार देवदत्तस्य अतिशयित्व विशिष्ट इच्छा नास्ति यदहं कारागारं गच्छामि, है कि नहीं, कारागारे संयोगः स्यात् इति देवदत्तस्य इच्छा नास्ति, हाँ, है कि नहीं। तर्हि तत्र किं भवति, अतः कारागार इत्यस्य किं न भविष्यति, न भविष्यति। यदि किं भवति अतः किं कर्तव्यं, तत्र तमपा संबंधगत अतिशयित्वम् एव द्योतयति, इच्छागत अतिशयित्वं न द्योतयति। तर्हि संबंधगत अतिशयित्वं किं, तर्हि सम्बन्धः कः, प्रथमं ज्ञातव्यः सम्बन्धः कः। तर्हि सम्बन्धः वर्तते व्यापार विशिष्ट फलाश्रयत्वरूपः सम्बन्धः। सम्बन्धः अत्र कः विवक्षितः, व्यापार विशिष्ट फलाश्रयत्वरूपः सम्बन्धः, व्यापार विशिष्ट फलाश्रयत्वरूपः सम्बन्धः वर्तते, व्यापार विशिष्ट फलाश्रयत्वरूपः सम्बन्धः अत्र विवक्षितः। तर्हि सम्बन्धः तत्र प्रकार स्वप्रयोज्य, तत्र संबंधे स्वप्रयोज्यत्व रूपम् अतिशयित्वं किं द्योतयति, तमपा द्योतयति, स्वप्रयोज्यत्व रूपम् अतिशयित्वं द्योतयति। तर्हि व्यापार विशिष्ट फलाश्रयत्व रूपः सम्बन्धः भवति, तत्र वैशिष्ट्यं च स्वप्रयोज्यत्वं, असवाचक धातु वाच्यत्वमपि किं भवति, कर्तृग्रहणात् आगच्छति, कर्तृ स्ववाचक धातु वाच्यत्वम् इति आगच्छति, समझे कि नहीं। तर्हि स्ववाचक धातु वाच्यत्वं तर्हि अर्थः भवति स्ववाचक धातु व्यापार विशिष्ट फलाश्रयत्व रूपः सम्बन्धः, वैशिष्ट्यं च स्ववाचक धातु वाच्यत्व स्वप्रयोज्यत्व उभय सम्बन्धेन। पुनः सम्बन्धस्य कुत्र अन्वयः भवति, एतादृशस्य सम्बन्धस्य कुत्र अन्वयः भवति, व्यापार विशिष्ट फलाश्रयत्व रूपः सम्बन्धः, इच्छायाम् अन्वयः भवति, कुत्र अन्वयः भवति, इच्छायां, स्वप्रकारकत्व सम्बन्धेन। तर्हि व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा, है कि नहीं, इच्छायाः निरूपितत्व सम्बन्धेन विषयतायाम् अन्वयः भवति। तर्हि व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तन्निरूपिता या विषयता, है कि नहीं, तादृश विषयतायाः आश्रय अन्वयः भवति, आश्रयस्य अभेदेन कारके अन्वयः भवति। तर्हि किं को अर्थः भवति, व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तन्निरूपिता या विषयता, तादृश विषयतावान् विषयतावत् कारकं कर्मसंज्ञं स्यात्, तादृश विषयतावत् भिन्नं कारकं, विषयतायाः विषये अन्वयः भवति, विषयस्य अभेदेन कारके अन्वयः भवति। तर्हि विषयतावत् भिन्नं कारकं कर्मसंज्ञं स्यात् इति, है कि नहीं, इति सूत्रस्य अर्थः निष्पद्यते। कर्तु इत्यस्य अर्थः कर्ता वर्तते, तर्हि ईप्सित तमम् इत्यस्य अर्थः निष्पन्नः अधुना, है कि नहीं। व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा तान्निरूपिता या विषयता, तादृश विषयतावद भिन्नं कारकं कर्मसंज्ञं स्यात्, चाहे विषयतावत् कह दो चाहे आश्रय कह दो,
है कि नहीं, विषयतावद भिन्नम चाहे विषयताश्रया भिन्नम कारकम कर्म संज्ञा से आदि कई बात है। वैशिष्ट्यंच स्ववाचक धातु स्वप्रयोज्यत्व संबंध है। पुनः कर्ता सूत्रे कर्तुः इति पदम् आगतं वर्तते। कर्तुः इत्यत्र षष्ठी विभक्ति वर्तते। केन सूत्रेण वर्तते? तर्हि अक्तस्य वर्तमाने अनेन सूत्रेण अत्र षष्ठी विभक्ति वर्तते। तो इस तरह से आप इसको जान लीजिएगा। कर्तुः में क्या हुई है भैया? तो षष्ठी व्यक्ति हुई है। किस सूत्र से हुई है? तो अक्तस्य वर्तमाने सूत्र से हुई है। कर्ता अर्थ में षष्ठी व्यक्ति है। तो कर्तुः इत्यत्र अक्तस्य वर्तमाने अनेन सूत्रेण कर्तरि अर्थे षष्ठी व्यक्ति भवति। अक्तस्य वर्तमाने अस्य सूत्रस्य अर्थः वर्तते वर्तमानार्थक अक्ता प्रत्यय योगे। वर्तमानार्थक योगे किं भवति? अक्ता प्रत्यांत तदादि योगे सति कर्तरि अर्थे षष्ठी स्यात्, है कि नहीं? कर्तरि अर्थे षष्ठी स्यात्। तर्हि वर्तमानार्थक अक्ता प्रत्ययः इप्सित् इत्यत्र अक्ता प्रत्ययः वर्तमानार्थक अक्ता प्रत्यांत तदादि इप्सित् इति तस्मिन् योगे सति कर्तुः इत्यत्र कर्ति शब्दात् कर्तरि अर्थे षष्ठी विभक्ति भवति। तर्हि कर्तुः इत्यत्र षष्ठी विभक्त्याः अर्थः कर्ता। पुनः अत्र जिज्ञासा भवति, भो कर्ता इत्यत्र प्रकृत्यर्थः अपि कर्ता वर्तते। यतो हि कर्तृशब्दात् षष्ठी विभक्ति भवति। तर्हि कर्तृ इत्यस्य अर्थः कर्ता। यतो हि कृ धातोः त्रिच् प्रत्ययः भवति, कर्तार्थे भवति। तर्हि कर्तृ इत्यस्य अर्थः कर्ता। पुनश्च षष्ठी इत्यस्यापि अर्थः कर्ता। तर्हि कर्ता कर्ता अर्थात् कर्ता इत्युक्ते व्यापाराश्रयः प्रकृत धातुपात प्रधानीभूत व्यापारः। तर्हि प्रकृत धातुपात प्रधानीभूताश्रयः प्रकृत्यर्थः, प्रकृत धातुपात प्रधानीभूत व्यापाराश्रयः प्रत्ययार्थः। तर्हि यत्र घटो घटः इति वा तत्र शाब्दबोधः न भविष्यति। यतो हि नियमः वर्तते उद्देश्यतावच्छेदक विधेयोरैक्यात् शाब्दबोधो न भवति। उद्देश्यतावच्छेदक विधेयोरैक्यात् शाब्दबोधो न भवति इति नियमः वर्तते। तर्हि यत्र यथा नीलो घटः, ये घटो घटः इत्यत्र घटम् उद्दिश्य घटत्वं विधीयते। घटम् उद्दिश्य घट, तर्हि उद्देश्यं किमस्ति? घटम् उद्देश्यं घटं वर्तते, उद्देश्यः घटः वर्तते, उद्देश्यतावच्छेदकं घटत्वं वर्तते। पुनश्च विधेयः अपि कः वर्तते? घटत्वं। यतो हि घटम् उद्दिश्य घटत्वं विधीयते। किं? घटम् उद्दिश्य घटत्वं विधीयते। तर्हि उद्देश्यं घटः, उद्देश्यः घटः, उद्देश्यतावच्छेदकं घटत्वं। विधेयः अपि विधेयमपि किं वर्तते? घटत्वमेव। तर्हि उद्देश्यतावच्छेदकम् उद्देश्यतावच्छेदक विधेयोऽत्र ऐक्यं वर्तते। उद्देश्यतावच्छेदक विधेयोरैक्ये किं न भवति? शाब्दबोधः। तर्हि यत्र शाब्दबोध तथैव प्रकृतस्थलेपि व्यापाराश्रयम् उद्देश्य व्यापाराश्रयत्वं विधीयते। तर्हि यत्र उद्देश्यतावच्छेदक विधेयोरैक्यः तत्र शाब्दबोधः न भवति। तर्हि कर्तुः इत्यस्मात् कथं बोधः इति जिज्ञासा उदेति। तर्हि तत्र वक्तव्यं भो अर्थात् तत्र अत्र प्रकृत्यर्थः व्यापाराश्रयः प्रत्ययार्थस्य आश्रयः। प्रकृत्यर्थः आश्रयः। तर्हि यत्र किं भवति? आश्रयम् उद्देश्य व्यापाराश्रयत्वं विधीयते। क्या? आश्रयम् उद्देश्य व्यापाराश्रयत्वं विधीयते। तर्हि उद्देश्यतावच्छेदकम् आश्रयत्वं वर्तते, अविधेयतावच्छेदकं च विधेयस्य व्यापाराश्रयः वर्तते। विधेयश्च व्यापाराश्रयः वर्तते। तर्हि यत्र उद्देश्यतावच्छेद विधेयांशे व्यापारस्य अधिकस्य भानं वर्तते, है कि नहीं? अतः भवति शाब्दबोधः। यथा घटो नीलघटः, घटो अत्र घटम् उद्दिश्य नीलघटत्वं विधीयते। तर्हि विधेयांशे किमस्ति? नीलस्य अधिकभानं भवति, अधिकावगाहि ज्ञानं भवति। अतः यथा तत्र बोधः भवति नीलाभिन्नो घटः, नीलाभिन्नो घटः, तथैव प्रकृतस्थलेपि किं भविष्यति? भिन्नः आश्रयः। व्यापाराश्रयस्य अभेद संबंधेन कुत्र अन्वयः भवति? आश्रये। तर्हि व्यापाराश्रयः भिन्नः आश्रयः, है कि नहीं? व्यापाराश्रयः भिन्नः आश्रयः सामान्य विशेषयोर अभेदान्वयः। तर्हि व्यापाराश्रयः विशेषः वर्तते, आश्रयः सामान्यः वर्तते। आश्रयः सामान्यः, व्यापाराश्रयः विशेषः। कस्य आश्रयः? व्यापाराश्रयः। आश्रयः सामान्यः, है कि नहीं? तर्हि व्यापाराश्रयस्य फलाश्रयः वा व्यापाराश्रयः वा कस्य आश्रयः? तर्हि व्यापाराश्रयः। तर्हि व्यापाराश्रयः विशेषः वर्तते, आश्रयः सामान्यः वर्तते। सामान्य विशेषयोर अभेदान्वयः इति धिया व्यापाराश्रयस्य आश्रय इत्यनेन सह अभेदान्वयः भवति। तर्हि व्यापाराश्रयः भिन्नः आश्रयः। व्यापाराश्रयः भिन्न आश्रय इति कर्तृपदार्थः सिद्ध्यति। कर्तुः इति पदार्थः कः भवति? कर्तुः इत्यस्मात् बोधः भवति व्यापाराश्रयः भिन्नः आश्रयः। तस्य च आश्रयस्य स्ववृत्तित्व संबंधेन कुत्र अन्वयः भवति? व्यापारे अन्वयः भवति। संबंधे विशेषणीभूतः यः व्यापारः तत्र अन्वयः भवति। क्या? संबंधे विशेषणीभूतः यः व्यापारः तत्र अन्वयः भवति स्ववृत्तित्व। हाँ, उस आश्रय का व्यापार में अन्वय नहीं होता। वृत्ति संबंध से कहाँ अन्वय होता है? इच्छा में होता है। हाँ, इच्छायाम अन्वय भवति। तर्हि किं भवति? प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रया भिन्नः यः आश्रयः
प्रकृत धातुपात प्रधानीभूत श्रेयाभिन्नः या आश्रयः तद्वृत्ति व्यापार विशिष्ट फलाश्रयत्व परारिका या इच्छा तन्निरूपिता या विषयता तादृश विषयतावद भिन्नं कारकं कर्म संज्ञं स्यात् इति अर्थः सिद्ध्यति। समझे कि नहीं? अस्य समन्वयः वैशिष्ट्यं च स्ववाचक धातुवाच्यत्व स्वप्रयोज्यते एतद् उभय सम्बन्धेन इति अर्थः आगच्छति। यदि पुनः कश्चित् वदति भो अत्र षष्ठ्यर्थः आश्रयमात्रं षष्ठ्यर्थः प्रकृत्यर्थश्च प्रकृतधातुपात प्रधानीभूत व्यापाराश्रयः किमर्थं भैया? तो बोल देना कि भैया प्रकृत्यर्थे धातुः वर्तते क्रीति तर्हि धातुना किमस्ति व्यापारस्य लाभः वर्तते अतः धातुनैव व्यापारस्य लभ्यत्वात् है कि अनन्यलभ्यो शब्दार्थः अनन्यलभ्यो हि शब्दार्थः इति न्यायेन आश्रयमात्रं प्रत्ययर्थः षष्ठ्यर्थः अनन्यलभ्यो हि शब्दार्थः यः अन्येन लभ्यः न भवति सैव किं भवति शब्दार्थः भवति शब्दस्य अर्थः भवति तर्हि अन्येन व्यापारस्य अन्येन लभ्यत्वात् धातुना लभ्यत्वात् व्यापारः षष्ठी शब्दार्थः न भवति षष्ठी प्रत्यार्थः न भवति है कि नहीं? अभी तो आश्रयमात्रं षष्ठ्यर्थः भवति ज्ञातं न वा? तर्हि विशेषणांशे अर्थात् विधेयांशे अधिकावगाह्यज्ञानस्य सत्त्वात् है कि नहीं? व्यापारस्य अधिकावगाह्यज्ञानसत्त्वात् किं भवति? भवति शाब्दबोधः यथा घटो नीलघटः इत्यत्र घटो नीलघटः इत्यत्र। अब इसका मतलब तदहि अर्थः अधुना सिद्धः वर्तते। प्रकृतधातुपात प्रधानीभूत व्यापाराश्रयाभिन्न आश्रयवृत्तियो व्यापारः तादृश आश्रयवृत्तिः व्यापार विशिष्ट ऐसा बोलना क्या? प्रकृतधातुपात प्रधानीभूत व्यापाराश्रयाभिन्न आश्रयवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तन्निरूपिता या विषयता तादृश विषयताश्रयाभिन्नं कारकं कर्म संज्ञं स्यात् इति सूत्रार्थः संपद्यते। पुनः तत्र वैशिष्ट्यञ्च स्ववाचकधातुवाच्यत्व स्वप्रयोज्यते तदुभय सम्बन्धेन अस्य लक्षणस्य समन्वयः क्रियते। यथा देवदत्तः ग्रामं गच्छति अत्र प्रकृतधातु गमधातु प्रकृतधातुपात्र प्रधानीभूत व्यापारः उत्तरदेश संयोगानुकूलो व्यापारः तदाश्रयः देवदत्तः तदभिन्नाश्रयः देवदत्तः सैव वर्तते। पुनश्च तदवृत्तिः या इच्छा कीदृशी इच्छा तदवृत्तिः या इच्छा कीदृशी इच्छा व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा इच्छा कीदृशी इच्छा व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा तर्हि व्यापार विशिष्ट व्यापारः अत्र कः उत्तरदेश संयोगानुकूलो व्यापारः तादृश व्यापार विशिष्टं फलं किम् उत्तरदेश संयोग रूपं फलं कथं केन सम्बन्धेन वैशिष्ट्यं तर्हि उभय सम्बन्धेन इत्युक्ते स्ववाचक धातुवाच्यत्व स्वप्रयोज्यते कथं तर्हि स्व अत्र व्यापारः कः व्यापारः उत्तरदेश संयोगानुकूलो व्यापारः यतो वैशिष्ट्यात् पूर्वं यः भवति सैव स्वपदेन गृह्यते तर्हि व्यापार विशिष्टं फलं तर्हि वैशिष्ट्यात् पूर्वं किम् अस्ति व्यापार वर्तते अतः व्यापारः एव स्वपदार्थः भवति तर्हि स्वव्यापारः तद्वाच उत्तरदेश संयोगानुकूलो व्यापारः स्व इत्युक्ते उत्तरदेश संयोगानुकूलो व्यापारः तद्वाचक धातुः गमधातुः तद्वाच्यत्वम् उत्तरदेश संयोग रूपे फले वर्तते यतो गम धातु नैव संयोगः अपि संयोग रूपं फलमपि वाच्यं वर्तते तर्हि स्ववाचक धातुवाच्यत्वम् उत्तरदेश संयोग रूपे फले गतं पुनश्च स्व उत्तरदेश संयोगानुकूलो व्यापारः तत्प्रयोज्यत्वं प्रयोज्यत्वम् इत्युक्ते जन्यत्वं जन्यजन्यान्यतरत्व एतदुभय सम्बन्धेन जन्यत्वं जन्यजन्यान्यतरत्वं इन दोनों में से कोई एक ले सकते हैं उभय नहीं है दोनों में से कोई एक जन्यत्व भी कहीं कहीं रहेगा कहीं साक्षात कहीं जन्य कहीं माने साक्षात जन्य रहेगा कहीं जन्य रहेगा परंपरा तो दोनों ले लेना यही प्रयोज्यत्व का फल है नहीं तो साक्षात क्या है जन्यत्व ही कह देते कहे लेकिन प्रयोज्यत्व कह दिए तो प्रयोज्यत्व से जन्य भी लिया जाएगा जो साक्षात जन्य होगा वो भी लिया जाएगा और जो जन्य से जन्य होगा वो भी ले लिया जाएगा समझे कि नहीं यहाँ तो साक्षात जन्य ही है जन्यत्व वाला प्रयोज्यत्व वाला है काम दो कृपया तो अत्र किमस्ति साक्षात जन्यत्वं वर्तते तो कथं तर्हि स्व उत्तरदेश संयोगानुकूलो व्यापारः तज्जन्यं फलं किमस्ति उत्तरदेश संयोग फलं यतो व्यापारेण फलं जन्यते तस्मात् किमस्ति यदा पादसञ्चलनं करोति तथैव उत्तरदेश संयोगो भविष्यति यदि एकत्र स्थायी भवति चेत् संयोगो भविष्यति तर्हि फलं किं भवति व्यापारेणैव जन्यं भवति तर्हि व्यापारः उत्तरदेश संयोगानुकूलो व्यापारः तज्जन्यं फलं उत्तरदेश संयोगरूपं फलम् अतः स्वप्रयोज्यत्वं गतं कुत्र संयोग रूपे फले
अतः स्ववाचक धातुवाच्यत्वं स्वप्रयोज्यत्वम् एतदुभय संबंधेन व्यापार उत्तरदेश संयोगानुकूल व्यापार विशिष्टं फलम उत्तरदेश संयोग रूपम फलम तादृश फलाश्रयत्व प्रकारिका इच्छा का तादृश फलाश्रयत्व प्रकारिका कर्तवृत्ति इच्छा है कि नहीं कर्तवृत्ति इच्छा कर्ता देवदत्ता तदवृत्ति इच्छा का वर्तते अयं ग्रामः मदवृत्ति व्यापार जन्य संयोगाश्रयो भवतु है कि नहीं मदवृत्ति व्यापार जन्य संयोगाश्रयो भवतु अयं ग्रामः इति इच्छा वर्तते तादृश इच्छी उद्देश्य तादृश इच्छीय विषयता कुत्र वर्तते ग्रामे वर्तते तादृश विषयताश्रय ग्रामं वर्तते अतः ग्रामस्य भवति विषयताश्रया भिन्नं कारकमपि ग्रामं वर्तते कारकमपि वर्तते क्रियायाः जनकं वर्तते है कि नहीं उत्तरदेश संयोग रूपस्य क्रियायाः फलस्य जनकं वर्तते अतः किमस्ति कारकमपि वर्तते अतः तस्य भवति कर्म संज्ञा तर्हि कर्म द्वितीय अनेन सूत्रेण द्वितीय व्यक्ते तर्हि ग्रामं देवदत्तः ग्रामं गच्छति इति प्रयोगस्य भवति सिद्धिः है कि नहीं देवदत्तः ग्रामं गच्छति इत्यस्मात् बोधश्च भवति देवदत्ताभिन्नैक आश्रय वृत्तिः देवदत्ताभिन्नैक आश्रय वृत्तिः वर्तमान कालिका उत्तरदेश वर्तमान कालिका ग्राम वृत्ति संयोगानुकूल व्यापार वर्तमान कालिका ग्राम वृत्ति संयोगानुकूल व्यापार है कि नहीं वर्तमान कालिका व्यापार और ग्राम वृत्ति संयोगानुकूलो व्यापार ग्राम में संयोग है इति ग्राम वृत्ति संयोगानुकूलो व्यापार ठीक है ना व्यापार मुख्य विशेषका शब्दबोधा भवति ज्ञातम न वा अथवा ऐसा भी कर सकते हो कि देवदत्ताभिन्नैक आश्रय वृत्ति देवदत्ताभिन्नैक आश्रय वृत्ति ग्राम कर्मकः उत्तरदेश संयोगानुकूलो व्यापार वर्तमान कालिका उत्तर संयोगानुकूलो व्यापार है कि नहीं अथवा ग्राम वृत्ति उत्तर देश संयोगानुकूलो व्यापार ग्राम वृत्ति कौन है उत्तर देश संयोग तदनुकूलो व्यापार ठीक है ना भैया ये व्यापार मुख्य विशेषका शब्दबोधा भवति पुनः जिज्ञासा भवति सूत्रे कर्तुः इति पदं किमर्थम् इति तर्हि वक्तव्यं मासे स्वसंबन्धाति इति प्रत्युदाहरणं दत्तं वर्तते प्रथमं प्रश्नकर्तुराशयः कः इति ज्ञातव्यः तर्हि प्रश्नकर्तुराशयः वर्तते यदि सूत्रे कर्तुः इति पदं न यदि कर्तुः सूत्रे पदं भवति तदा किं भवति आब्धात्वर्थः यः सम्बन्धः स च सम्बन्धः व्यापारविशिष्टफलाश्रयत्वरूपः सम्बन्धः गृह्यते सूत्रे कर्तृपदोपादानं वर्तते अतः प्रत्यासत्तिन्यायेन कर्तृपदार्थविशेषणीभूतः यः व्यापारः तद्वारकः सम्बन्धः गृह्यते अत एव एतादृशः सम्बन्धः भवति व्यापारविशिष्टफलाश्रयत्वरूपः सम्बन्धः व्यापारविशिष्टफलाश्रयत्वरूपः सम्बन्धः यदि सूत्रे कर्तृपदं न स्यात् तर्हि कर्तृद्वारकः तत्र कर्तृपदार्थविशेषणीभूत व्यापारोऽपि न भविष्यति अतः व्यापारद्वारकः सम्बन्धस्य लाभो न भविष्यति अतः तादृशसम्बन्धस्य लाभाय सूत्रे कर्तृपदम् आवश्यकमिति चेत् तर्हि न वक्तव्यं यतोहि अत्र कारकाधिकारे सूत्रे एषः पठिता एतत् सूत्रं कारकाधिकारे पठितं वर्तते तर्हि कारकस्य अधिकारो अत्र आगच्छति तर्हि कारकं किं भवति क्रियाजनकत्वं कारकत्वं कारकं किं भवति क्रियाजनकत्वं कारकत्वम् अथवा क्रियान्वित्वं कारकत्वं व्यापाराश्रयत्वं वा कारकत्वम् अर्थात् कारकं किं भवति व्यापाराश्रयं भवति व्यापारस्य जनकं भवति तर्हि तत्रापि व्यापारः वर्तते तर्हि तेनैव कर्तृपदार्थे विशेषणीभूतः यः व्यापारः तेन व्यापारद्वारेणैव सम्बन्धः गृह्यते तर्हि व्यापारद्वारक कारकवृत्ति व्यापारद्वारक सम्बन्ध व्यापारविशिष्टफलाश्रयत्वरूप सम्बन्धस्य लाभो भविष्यति अतः सूत्रे यदि कर्तृपदोपादानं न क्रियते तदापि तर्हि सूत्रे कर्तृपदोपादानं किमर्थं तथा च अर्थः अपि भवति कारकवृत्ति व्यापारविशिष्टफलाश्रयत्व प्रकारिकाया इच्छा तन्निरूपिताया यथा कर्तृवृत्ति व्यापारविशिष्ट तथैव कारकवृत्ति व्यापारविशिष्ट उच्यते बस अन्यत् सर्वं तदेव वर्तते तर्हि कारकवृत्ति व्यापारविशिष्टफलाश्रयत्व प्रकारिकाया इच्छा तन्निरूपिताया विषयता तादृशविषयतावदभिन्नं कारकं कर्मसंज्ञं स्यात् इति सूत्रार्थो भविष्यति वैशिष्ट्यं च सवाचकधातुवाच्यत्व स्वप्रयोजकत्वसम्बन्धेन तर्हि उक्तं यदि एतादृशः अर्थः क्रियते तर्हि मासे कर्तृपदं नोच्यते कर्तृपदं सूत्रे उपादानं न क्रियते केवलं कारकवृत्ति व्यापारविशिष्टफलाश्रयत्व इति एतादृशः अर्थः क्रियते तर्हि मासे स्वसंबन्धाति इत्यत्र मास इत्यस्य मासानां कर्मत्वं भविष्यति है कि नहीं मासानां कर्मत्वापत्तिदोषः कथमिति चेदुच्यते मासे स्वसंबन्धाति कः
देवदत्तः तर्हि मासेषु अश्वं बध्नाति अत्र कारकं किं वर्तते अश्व वर्तते कारकं किम् अश्व कर्मकारकं वर्तते अश्व इति तत् कारकवृत्तिव्यापारः गलविलादसंयोगानुकूलो व्यापारः तर्हि यत् कारक अश्व वर्तते कारकवृत्तिव्यापारः कः गलविलाद संयोगानुकूलो व्यापारः है। अरे अश्व क्या करता है खाता है कैर तो खाने का प्रयास करेगा अश्व कैर तो खाना माने गलविलाद संयोगानुकूलो व्यापारः है। कारक वृत्ति व्यापारः गलविलाद संयोगानुकूलो व्यापारः तादृश व्यापार विशिष्टं फलं गलविलाद संयोग रूपं फलं तादृश फलस्य आश्रयः तद प्रकारिका इच्छा है तादृश फलाश्रय तो प्रकारिका इच्छा फलाश्रय मासाः है। अरे गलविलाद संयोग का आश्रय कौन होंगे मांस होंगे जिसको खाएगा उसी में ना संयोग रहेगा। आप रोटी खाते हो तो गलविलाद से संयोग किसका होता है रोटिका का इसलिए रोटिका में खा देती क्या यार उसी तरह से खाएगा कौन अश्व खाएगा तो गलविलाद संयोग किसका होगा अश्व का होगा किस में होगा तो मांस में होगा उलाद में होगा समझे कि नहीं। तो गलविलाद संयोगाश्रय मासा है कि नहीं गलविलाद संयोगाश्रया मासाः है कि नहीं। अतः तत्प्रकारिका इच्छा कैर फलाश्रय तो प्रकारिका या इच्छा एते मासाः एते मम व्यापार जन यानी कि गलविलाद संयोग रूप गलविलाद संयोगानुकूल व्यापार जन्य गलविलाद संयोगानुकूल व्यापार जन्य फलाश्रया भवन्तु इति तर्हि तादृश इच्छा निरूपिता या विषयता तादृश विषयता श्रेयाभिन्नं का विषयता कुत्र वर्तते मासेषु विषयता श्रेयाभिन्नं कारकं किमस्ति मासा इति तेषां भवति कर्मत्वं तर्हि मासेषु इत्यस्य स्थाने मासान् इति प्रयोगापत्तिः मासान् अश्वं बध्नाति इति प्रयोगापत्तिः देवदत्तः मासान् अश्वान् बध्नाति इति प्रयोगापत्तिः है कि नहीं। तस्माद् अवश्यमेव कर्तृपदं सूत्रे उपादानं करणीयं यदि कर्तृपदोपादानं क्रियते तर्हि कर्ता कः तर्हि अत्र कर्ता तु का वर्तते देवता वर्तते तद्वृत्तिव्यापारः रज्जुशंख संयोगानुकूलो व्यापारः। अरे देवदत्त बांध रहा अश्व को कहे खूंटे से देवदत्त क्या कर रहा है अश्व को बांध रहा तो देवदत्त क्या कर रहा बांध रहा है बध्नाति देवदत्तः अश्वं बध्नाति तर्हि देवदत्त किं करोति बध्नाति रज्जुशंख संयोगानुकूल व्यापारं करोति तर्हि कर्तवृत्तिव्यापारः रज्जुशंख संयोगानुकूलो व्यापारः तादृश व्यापार विशिष्टं फलं रज्जुशंख संयोग रूपं फलं तादृश तत्फलाश्रय तादृश फलस्य आश्रयः कः वर्तते शंकुः वर्तते नहीं रज्जुशंकु संयोगः कस्य भविष्यति अश्वस्य भविष्यति तर्हि रज्जुशंकु संयोगाश्रयः कः वर्तते अश्वः वर्तते अतः संयोगाश्रयस्य अश्वस्य किं भवति कर्मसंज्ञा भवति मासानां न भवति मासाः कर्तवृत्तिव्यापारजन्य प्रतिवृत्तिव्यापार विशिष्ट फलाश्रया मासाः न सन्ति अपितु कर्मवृत्ति व्यापार विशिष्ट फलाश्रयाः सन्ति कर्म अश्व है तदवृत्ति व्यापार विशिष्ट फलाश्रयाः मासाः सन्ति न तु कर्तवृत्ति व्यापार विशिष्ट फलाश्रयाः सन्ति अतः मासानां न भवति कर्मत्वम् अतः कर्तृपदोपादानं करणीयम् इति अस्य तस्मात् कर्तुः इत्यस्य फलं वर्तते मासेषु अश्वं बध्नाति इति है कि नहीं मासानां कर्मत्वं न भवति एतादृशं फलं वर्तते। अग्रे तमपग्रहणं किम्